सहस्रपाद भूमिं विश्वतो वृत्वा यतिष्ठत्दशाङ्गुलम् पुरुष एवेदगो सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा ज्यायागतमग्रतः देवा अयजन्त ऋषयश्च ये मातीकाशगो हृदयं चाप्यधोमुखम् अधोनिष्ठ्याविदस्याभ्यामुपविधिरूक्ष्मं तस्मिन् तस्य मध्ये महालक्ष्मीर्भागदुत्तरं सधस्थं विचक्रमाणस्त्रेभो श्रियं वासय मे कुले मातरुस्निग्धानि चिक्लीतवसमे गृहे देवीं मातरं श्रियं वासय मे कुलेभ्यो दधाति श्रियं वसां विष्णुपत्न्यघोरास्येषाणां विश्वान्तिः नमो वाचेया चोदिताय चानुदिता तस्यै वाचे स्वह्यप्रतिष्ठः स भूयाद्यो आवादवाहि भेषजं विवादवाहि यद्रपः हि विश्वभेषे प्रभवायो घोषितादिशत् इन्द्रस्य गृहो ब्रह्मासि देव प्रत्यक्षं ब्रह्मा